धातो दोषभेदीयाध्यायं व्याख्यास्यामः। इति हस्माहुरात्रेयादयो महर्षयः। पक्वाशयकटीसक्ति श्रोत्रास्थिस्पर्शनेन्द्रियम् स्थानं वातस्य तत्रापि पक्वाधानं विशेषतः पक्वाशयकटीसक्तिश्रोत्रास्थिस्पर्शनेन्द्रियम् स्थानं वातस्य तत्रापि पक्वाधानं विशेषतः पक्वाशयकटीसक्तिश्रोत्रास्थिस्पर्शनेन्द्रियम् स्थानं वातस्य तत्रापि पक्वाधानं विशेषतः पक्वाशयकटीसक्तिश्रोत्रास्थिस्पर्शनेन्द्रियम् स्थानं वातस्य तत्रापि पक्वाधानं विशेषतः नाभिरामाशयस्वेदः लसीकारुधिरं रसः दृक्स्पर्शनं च पित्तस्य नाभिरत्र विशेषतः नाभिरामाशयस्वेदो लसीकारुधिरं रसः दृक्स्पर्शनं च पित्तस्य नाभिरत्र विशेषतः नाभिरामाशयस्वेदो लसीकारुधिरं रसः दृक्स्पर्शनं च पित्तस्य नाभिरत्र विशेषतः नाभिरामाशयस्वेदो लसीकारुधिरं रसः दृक्स्पर्शनं च पित्तस्य नाभिरत्र विशेषतः उरः कण्ठशिरः क्लोम पर्वाण्यामाशयो रसः मेदोघ्राणं च जिह्वा च कफस्य सुतरामुरः उरः कण्ठशिरः क्लोम पर्वाण्यामाशयो रसः मेदोघ्राणं च जिह्वा च कफस्य सुतरामुरः उरः कण्ठशिरः क्लोम पर्वाण्यामाशयो रसः मेदोघ्राणं च जिह्वा च कफस्य सुतरामुरः उरः कण्ठशिरः क्लोम पर्वाण्यामाशयो रसः मेदोघ्राणं च जिह्वा च कफस्य सुतरामुरः प्राणादिभेदात् पञ्चात्मा वायुः प्राणोऽत्र उरः कण्ठचरो बुद्धि हृदयेन्द्रियचित्तधृक् ष्ठीवनक्षवथूद्गार निःश्वासान्न प्रवेशकृत् प्राणादिभेदात् पञ्चात्मा वायुः प्राणोऽत्र उरः कण्ठचरो बुद्धि हृदयेन्द्रियचित्तधृक्
पुरः कण्ठचरो बुद्धिहृदयेन्द्रियचित्तधृक् ष्ठीवनक्षवथूद्गारनिःश्वासान्नप्रवेशकृत् ष्ठीवनक्षवथूद्गारनिःश्वासान्नप्रवेशकृत् प्राणादिभेदात् पञ्चात्मा वायुः प्राणोऽत्रमूर्धगः पुरः कण्ठचरो बुद्धिहृदयेन्द्रियचित्तधृक् ष्ठीवनक्षवथूद्गारनिःश्वासान्नप्रवेशकृत् प्राणादिभेदात् पञ्चात्मा वायुः प्राणोऽत्रमूर्धगः पुरः कण्ठचरो बुद्धिहृदयेन्द्रियचित्तधृक् ष्ठीवनक्षवथूद्गारनिःश्वासान्नप्रवेशकृत् पुरस्थानमुदानस्य नासानाभिगलांश्चरेत् वाक्प्रवृत्तिप्रयत्नोर्जा बलवर्णस्मृतिक्रियः पुरस्थानमुदानस्य नासानाभिगलांश्चरेत् वाक्प्रवृत्तिप्रयत्नोर्जा बलवर्णस्मृतिक्रियः पुरस्थानमुदानस्य नासानाभिगलांश्चरेत् वाक्प्रवृत्तिप्रयत्नोर्जा बलवर्णस्मृतिक्रियः पुरस्थानमुदानस्य नासानाभिगलांश्चरेत् वाक्प्रवृत्तिप्रयत्नोर्जा बलवर्णस्मृतिक्रियः व्यानो हृदि स्थितः कृत्स्न देहचारी महाजवः गत्यपक्षेपणोत्क्षेप निमेषोन्मेषणादिकाः प्रायः सर्वाः क्रियास्तस्मिन् प्रतिबद्धाः शरीरिणाम् व्यानो हृदि स्थितः कृत्स्न देहचारी महाजवः गत्यपक्षेपणोत्क्षेप निमेषोन्मेषणादिकाः प्रायः सर्वाः क्रियास्तस्मिन् प्रतिबद्धाः शरीरिणाम् व्यानो हृदि स्थितः कृत्स्न देहचारी महाजवः गत्यपक्षेपणोत्क्षेप निमेषोन्मेषणादिकाः प्रायः सर्वाः क्रियास्तस्मिन् प्रतिबद्धाः शरीरिणाम् व्यानो हृदि स्थितः कृत्स्न देहचारी महाजवः गत्यपक्षेपणोत्क्षेप निमेषोन्मेषणादिकाः प्रायः सर्वाः क्रियास्तस्मिन् प्रतिबद्धाः शरीरिणाम् समानोऽग्निसमीपस्थः कोष्ठे चरति सर्वतः अन्नं गृह्णाति पचति विवेचयति मुञ्चति समानोऽग्निसमीपस्थः कोष्ठे चरति सर्वतः अन्नं गृह्णाति पचति विवेचयति मुञ्चति समानोऽग्निसमीपस्थः कोष्ठे चरति सर्वतः
अन्नं गृह्णाति पचति विवेचयति मुञ्चति समानोऽग्निसमीपस्थः कोष्ठे चरति सर्वतः अन्नं गृह्णाति पचति विवेचयति मुञ्चति अपानोपानगश्रोणि बस्तिमेढ्रोरुगोचरः शुक्रार्तवशकृन्मूत्र गर्भनिष्क्रमणक्रियः अपानोपानगश्रोणि बस्तिमेढ्रोरुगोचरः शुक्रार्तवशकृन्मूत्र गर्भनिष्क्रमणक्रियः अपानोपानगश्रोणि बस्तिमेढ्रोरुगोचरः शुक्रार्तवशकृन्मूत्र गर्भनिष्क्रमणक्रियः अपानोपानगश्रोणि बस्तिमेढ्रोरुगोचरः शुक्रार्तवशकृन्मूत्र गर्भनिष्क्रमणक्रियः पित्तं पञ्चात्मकं तत्र पक्वामाशयमध्यगम् पञ्चभूतात्मकत्वेऽपि यत्तैजसगुणोदयात् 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 त्यक्तद्रवत्वं पाकादि कर्मणानलशब्दितम् पचत्यन्नं विभजते सारकिट्टौ पृथक् तथा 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 तत्रस्थमेव पित्तानां शेषाणामप्यनुग्रहम् करोति बलदानेन पाचकं नाम तत्स्मृतम् तत्रस्थमेव पित्तानां शेषाणामप्यनुग्रहम् करोति बलदानेन पाचकं नाम तत्स्मृतम् तत्रस्थमेव पित्तानां शेषाणामप्यनुग्रहम् करोति बलदानेन पाचकं नाम तत्स्मृतम्
तत्रस्थमेव पित्तानां शेषाणामप्यनुग्रहम् करोति बलदानेन पाचकं नाम तत्स्मृतम् आमाशयाश्रयं पित्तं रञ्जकं रसरञ्जनात् आमाशयाश्रयं पित्तं रञ्जकं रसरञ्जनात् बुद्धिमेधाभिमानाद्यैः अभिप्रेतार्थसाधनात् साधकं हृद्गतं पित्तं रूपालोचनतस्मृतं दृक्स्थमालोचकं त्वक्स्थं भ्राजकं भ्राजनात्वचः बुद्धिमेधाभिमानाद्यैरभिप्रेतार्थसाधनात् साधकं हृद्गतं पित्तं रूपालोचनतस्मृतं दृक्स्थमालोचकं त्वक्स्थं भ्राजनात्वचः बुद्धिमेधाभिमानाद्यैरभिप्रेतार्थसाधनात् साधकं हृद्गतं पित्तं रूपालोचनतस्मृतं दृक्स्थमालोचकं त्वक्स्थं भ्राजकं भ्राजनात्वचः बुद्धिमेधाभिमानाद्यैरभिप्रेतार्थसाधनात् साधकं हृद्गतं पित्तं रूपालोचनतस्मृतं दृक्स्थमालोचकं त्वक्स्थं भ्राजकं भ्राजनात्वचः श्लेष्मा तु पञ्चधोरस्थः सत्रिकस्य स्ववीर्यतः हृदयस्यान्नवीर्याच्च तत्स्थ एवाम्बुकर्मणा कफधाम्नां च शेषाणां यत्करोत्यवलम्बनम् श्लेष्मा तु पञ्चधोरस्थः सत्रिकस्य स्ववीर्यतः हृदयस्यान्नवीर्याच्च तत्स्थ एवाम्बुकर्मणा कफधाम्नां च शेषाणां यत्करोत्यवलम्बनम् श्लेष्मा तु पञ्चधोरस्थः सत्रिकस्य स्ववीर्यतः हृदयस्यान्नवीर्याच्च तत्स्थ एवाम्बुकर्मणा कफधाम्नां च शेषाणां यत्करोत्यवलम्बनम् श्लेष्मा तु पञ्चधोरस्थः सत्रिकस्य स्ववीर्यतः हृदयस्यान्नवीर्याच्च तत्स्थ एवाम्बुकर्मणा कफधाम्नां च शेषाणां यत्करोत्यवलम्बनम् अतोऽवलम्बकश्लेष्मा यस्त्वामाशय संस्थितः
यस्त्वामाशय संस्थितः क्लेदकस्सोन्नसङ्घात क्लेदनाद्रसबोधनात् अतोऽवलम्बकश्लेष्मा यस्त्वामाशय संस्थितः अतोऽवलम्बकश्लेष्मा यस्त्वामाशय संस्थितः क्लेदकस्सोन्नसङ्घात क्लेदनाद्रसबोधनात् अतोऽवलम्बकश्लेष्मा यस्त्वामाशय संस्थितः क्लेदकस्सोन्नसङ्घात क्लेदनाद्रसबोधनात् अतोऽवलम्बकश्लेष्मा यस्त्वामाशय संस्थितः क्लेदकस्सोन्नसङ्घात क्लेदनाद्रसबोधनात् बोधको रसनास्थायी शिरः संस्थोक्षतर्पणात् तर्पकः सन्धिसंश्लेषात् श्लेषकः सन्धिषु स्थितः बोधको रसनास्थायी शिरः संस्थोक्षतर्पणात् तर्पकः सन्धिसंश्लेषात् श्लेषकः सन्धिषु स्थितः बोधको रसनास्थायी शिरः संस्थोक्षतर्पणात् तर्पकः सन्धिसंश्लेषात् श्लेषकः सन्धिषु स्थितः बोधको रसनास्थायी शिरः संस्थोक्षतर्पणात् तर्पकः सन्धिसंश्लेषात् श्लेषकः सन्धिषु स्थितः इति प्रायेण दोषाणां स्थानान्यविकृतात्मनां व्यापिनामपि जानीयात् कर्माणि च पृथक् पृथक् इति प्रायेण दोषाणां स्थानान्यविकृतात्मनां व्यापिनामपि जानीयात् कर्माणि च पृथक् पृथक् इति प्रायेण दोषाणां स्थानान्यविकृतात्मनां व्यापिनामपि जानीयात् कर्माणि च पृथक् इति प्रायेण दोषाणां स्थानान्यविकृतात्मनां व्यापिनामपि जानीयात् कर्माणि च पृथक् उष्णेन युक्ता रूक्षाद्याः वायोः कुर्वन्ति सञ्चयम् शीतेन कोपमुष्णेन शमं स्निग्धादयो गुणाः उष्णेन युक्ता रूक्षाद्या वायोः कुर्वन्ति सञ्चयम् शीतेन कोपमुष्णेन शमं स्निग्धादयो गुणाः उष्णेन
रूक्षाद्या वायोः कुर्वन्ति सञ्चयम् शीतेन कोपमुष्णेन शमं स्निग्धादयो गुणाः उष्णेन युक्ता रूक्षाद्या वायोः कुर्वन्ति सञ्चयम् शीतेन कोपमुष्णेन शमं स्निग्धादयो गुणाः शीतेन युक्तास्तीक्ष्णाद्याः चयं पित्तस्य कुर्वते उष्णेन कोपं मन्दाद्याः शमं शीतोपसंहिताः शीतेन युक्तास्तीक्ष्णाद्याश्चयं पित्तस्य कुर्वते उष्णेन कोपं मन्दाद्याः शमं शीतोपसंहिताः शीतेन युक्तास्तीक्ष्णाद्याश्चयं पित्तस्य कुर्वते उष्णेन कोपं मन्दाद्याः शमं शीतोपसंहिताः शीतेन युक्तास्तीक्ष्णाद्याश्चयं पित्तस्य कुर्वते उष्णेन कोपं मन्दाद्याः शमं शीतोपसंहिताः शीतेन युक्तास्निग्धाद्याः कुर्वते श्लेष्मणश्चयम् उष्णेन कोपं तेनैव गुणारूक्षादयः शमम् शीतेन युक्तास्निग्धाद्याः कुर्वते श्लेष्मणश्चयम् उष्णेन कोपं तेनैव गुणारूक्षादयः शमम् शीतेन युक्तास्निग्धाद्याः कुर्वते श्लेष्मणश्चयम् उष्णेन कोपं तेनैव गुणारूक्षादयः शमम् शीतेन युक्तास्निग्धाद्याः कुर्वते श्लेष्मणश्चयम् उष्णेन कोपं तेनैव गुणारूक्षादयः शमम् चयो वृद्धिस्वधाम्येव प्रद्वेषो वृद्धिहेतुषु विपरीतगुणेच्छा च कोपस्तून्मार्गगामिता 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 लिङ्गानां दर्शनं स्वेषाम् अस्वास्थ्यं रोगसम्भवः
स्वस्थानस्थस्य समता स्वस्थानस्थस्य समता विकारासम्भवः शमः विकारासम्भवः शमः लिङ्गानां दर्शनं स्वेषामस्वास्थ्यं रोगसम्भवः लिङ्गानां दर्शनं स्वेषामस्वास्थ्यं रोगसम्भवः स्वस्थानस्थस्य समता विकारासम्भवः शमः स्वस्थानस्थस्य समता विकारासम्भवः शमः लिङ्गानां दर्शनं स्वेषामस्वास्थ्यं रोगसम्भवः स्वस्थानस्थस्य समता विकारासम्भवः शमः लिङ्गानां दर्शनं स्वेषामस्वास्थ्यं रोगसम्भवः स्वस्थानस्थस्य समता विकारासम्भवः शमः चयप्रकोपप्रशमाः चयप्रकोपप्रशमाः वायोर्ग्रीष्मादिषु त्रिषु वर्षादिषु तु पित्तस्य श्लेष्मणः शिशिरादिषु चयप्रकोपप्रशमा वायोर्ग्रीष्मादिषु त्रिषु चयप्रकोपप्रशमा वायोर्ग्रीष्मादिषु त्रिषु वर्षादिषु तु पित्तस्य श्लेष्मणः शिशिरादिषु चयप्रकोपप्रशमा वायोर्ग्रीष्मादिषु त्रिषु वर्षादिषु तु पित्तस्य श्लेष्मणः शिशिरादिषु चयप्रकोपप्रशमा वायोर्ग्रीष्मादिषु त्रिषु वर्षादिषु तु पित्तस्य श्लेष्मणः शिशिरादिषु चीयते लघुरूक्षाभिः ओषधीभिः समीरणः तद्विधस्तद्विधे देहे कालस्यौष्ण्यान्न कुप्यति चीयते लघुरूक्षाभिरोषधीभिः समीरणः तद्विधस्तद्विधे देहे कालस्यौष्ण्यान्न कुप्यति चीयते लघुरूक्षाभिरोषधीभिः समीरणः तद्विधस्तद्विधे देहे कालस्यौष्ण्यान्न कुप्यति चीयते लघुरूक्षाभिरोषधीभिः समीरणः तद्विधस्तद्विधे देहे कालस्यौष्ण्यान्न कुप्यति अद्भिरम्लविपाकाभिः ओषधीभिश्च तादृशम् पित्तं याति च यं कोपं न तु कालस्य शैत्यतः अद्भिरम्लविपाकाभिरोषधीभिश्च तादृशम् पित्तं याति च यं कोपं न तु कालस्य शैत्यतः अद्भिरम्लविपाकाभिरोषधीभिश्च तादृशम् पित्तं याति च यं कोपं न तु कालस्य शैत्यतः अद्भिरम्लविपाकाभिरोषधीभिश्च तादृशम् पित्तं याति च यं कोपं न तु कालस्य शैत्यतः चीयते
चीयते स्निग्धशीताभिः उदकौषधिभिः कफः उदकौषधिभिः कफः तुल्येऽपि काले देहे च तुल्येऽपि काले देहे च स्कन्नत्वान्न प्रकुप्यति स्कन्नत्वान्न प्रकुप्यति चीयते स्निग्धशीताभिरुदकौषधिभिः कफः चीयते स्निग्धशीताभिरुदकौषधिभिः कफः तुल्येऽपि काले देहे च स्कन्नत्वान्न प्रकुप्यति तुल्येऽपि काले देहे च स्कन्नत्वान्न प्रकुप्यति चीयते स्निग्धशीताभिरुदकौषधिभिः कफः तुल्येऽपि काले देहे च स्कन्नत्वान्न प्रकुप्यति चीयते स्निग्धशीताभिरुदकौषधिभिः कफः तुल्येऽपि काले देहे च स्कन्नत्वान्न प्रकुप्यति इति कालस्वभावोऽयम् आहारादिवशात् पुनः चयादीन्यान्ति सद्योऽपि दोषाः कालेऽपि वानतु इति कालस्वभावोऽयमाहारादिवशात् पुनः चयादीन्यान्ति सद्योऽपि दोषाः कालेऽपि वानतु चयादीन्यान्ति सद्योऽपि दोषाः कालेऽपि वानतु इति कालस्वभावोऽयमाहारादिवशात् पुनः चयादीन्यान्ति सद्योऽपि दोषाः कालेऽपि वानतु इति कालस्वभावोऽयमाहारादिवशात् पुनः चयादीन्यान्ति सद्योऽपि दोषाः कालेऽपि वानतु व्याप्नोति सहसा देहम् आपादतलमस्तकम् निवर्तते तु कुपितः मलोल्पाल्पं जलौघवत् व्याप्नोति सहसा देहमापादतलमस्तकम् निवर्तते तु कुपितो मलोल्पाल्पं जलौघवत् व्याप्नोति सहसा देहमापादतलमस्तकम् निवर्तते तु कुपितो मलोल्पाल्पं जलौघवत् व्याप्नोति सहसा देहमापादतलमस्तकम् निवर्तते तु कुपितो मलोल्पाल्पं जलौघवत् नानारूपैरसङ्ख्येयैः विकारैः कुपितामलाः तापयन्ति तनुं तस्मात् तद्धेत्वा कृतिसाधनम् शक्यं नैकैकशो वक्तुम् अतः सामान्यमुच्यते नानारूपैरसङ्ख्येयैर्विकारैः कुपितामलाः तापयन्ति तनुं तस्मात् तद्धेत्वा कृतिसाधनम् शक्यं नैकैकशो वक्तुमतः सामान्यमुच्यते
शक्यं नैकैकशो वक्तुमतः सामान्यमुच्यते नानारूपैरसङ्ख्येयैर्विकारैः कुपितामलाः तापयन्ति तनुं तस्मात् तद्धेत्वाकृतिसाधनम् शक्यं नैकैकशो वक्तुमतः सामान्यमुच्यते नानारूपैरसङ्ख्येयैर्विकारैः कुपितामलाः तापयन्ति तनुं तस्मात् तद्धेत्वाकृतिसाधनम् शक्यं नैकैकशो वक्तुमतः सामान्यमुच्यते दोषा एव हि सर्वेषां रोगाणामेककारणम् यथा पक्षी परिपतन् सर्वतः सर्वमप्यहः छायामत्येति नात्मीयाम् यथा वा कृत्स्नमप्यदहत् दोषा एव हि सर्वेषां रोगाणामेककारणम् यथा पक्षी परिपतन् सर्वतः सर्वमप्यहः छायामत्येति नात्मीयाम् यथा वा कृत्स्नमप्यदहत् दोषा एव हि सर्वेषां रोगाणामेककारणम् यथा पक्षी परिपतन् सर्वतः सर्वमप्यहत् छायामत्येति नात्मीयाम् यथा वा कृत्स्नमप्यदहत् दोषा एव हि सर्वेषां रोगाणामेककारणम् यथा पक्षी परिपतन् सर्वतः सर्वमप्यहत् छायामत्येति नात्मीयाम् यथा वा कृत्स्नमप्यदहत् विकारजातं विविधम् त्रीन् गुणान्नातिवर्तते तथा स्वधातु वैषम्य निमित्तमपि सर्वदा विकारजातं त्रीन् दोषान् तेषां कोपेतु कारणम् विकारजातं विविधं त्रीन् गुणान्नातिवर्तते तथा स्वधातु वैषम्य निमित्तमपि सर्वदा विकारजातं त्रीन् दोषान् तेषां कोपेतु कारणम् विकारजातं विविधं त्रीन् गुणान्नातिवर्तते तथा स्वधातु वैषम्य निमित्तमपि सर्वदा विकारजातं त्रीन् दोषान् तेषां कोपेतु कारणम् विकारजातं विविधं त्रीन् गुणान्नातिवर्तते तथा स्वधातु वैषम्य निमित्तमपि सर्वदा विकारजातं त्रीन् दोषान् तेषां कोपेतु कारणम् अर्थैरसात्म्यैः संयोगः कालः कर्म च दुष्कृतम् हीनातिमिथ्यायोगेन
भिद्यते तत्पुनस्त्रिधा भिद्यते तत्पुनस्त्रिधा अर्थैरसाज्ञैः संयोगः कालः कर्म च दुष्कृतम् अर्थैरसाज्ञैः संयोगः कालः कर्म च दुष्कृतम् हीनातिमिथ्या योगेन भिद्यते तत्पुनस्त्रिधा हीनातिमिथ्या योगेन भिद्यते तत्पुनस्त्रिधा अर्थैरसाज्ञैः संयोगः कालः कर्म च दुष्कृतम् हीनातिमिथ्या योगेन भिद्यते तत्पुनस्त्रिधा अर्थैरसाज्ञैः संयोगः कालः कर्म च दुष्कृतम् हीनातिमिथ्या योगेन भिद्यते तत्पुनस्त्रिधा हीनोऽर्थेनेन्द्रियस्याल्पः हीनोऽर्थेनेन्द्रियस्याल्पः संयोगस्वेन नैव वा संयोगस्वेन नैव वा अतियोगोऽतिसंसर्गः अतियोगोऽतिसंसर्गः सूक्ष्मभासुरभैरवम् सूक्ष्मभासुरभैरवम् हीनोऽर्थेनेन्द्रियस्याल्पः संयोगस्वेन नैव वा हीनोऽर्थेनेन्द्रियस्याल्पः संयोगस्वेन नैव वा अतियोगोऽतिसंसर्गः सूक्ष्मभासुरभैरवम् अतियोगोऽतिसंसर्गः सूक्ष्मभासुरभैरवम् हीनोऽर्थेनेन्द्रियस्याल्पः संयोगस्वेन नैव वा अतियोगोऽतिसंसर्गः सूक्ष्मभासुरभैरवम् हीनोऽर्थेनेन्द्रियस्याल्पः संयोगस्वेन नैव वा अतियोगोऽतिसंसर्गः सूक्ष्मभासुरभैरवम् अत्यासन्नातिदूरस्थम् विप्रियं विकृतादि च विप्रियं विकृतादि च यदक्ष्णावीक्ष्यते रूपम् मिथ्यायोगः स दारुणः मिथ्यायोगः स दारुणः अत्यासन्नातिदूरस्थं विप्रियं विकृतादि च अत्यासन्नादिदूरस्थं विप्रियं विकृतादि च यदक्ष्णावीक्ष्यते रूपं मिथ्यायोगः स दारुणः यदक्ष्णावीक्ष्यते रूपं मिथ्यायोगः स दारुणः अत्यासन्नातिदूरस्थं विप्रियं विकृतादि च यदक्ष्णावीक्ष्यते रूपं मिथ्यायोगः स दारुणः अत्यासन्नातिदूरस्थं विप्रियं विकृतादि च यदक्ष्णावीक्ष्यते रूपं मिथ्यायोगः स दारुणः एवमत्युच्चपूत्यादीन् इन्द्रियार्थान्यथा यथम् विद्यात् कालस्तु शीतोष्ण वर्षाभेदात् त्रिधा मतः एवमत्युच्चपूत्यादीनिन्द्रियार्थान्यथा यथम् विद्यात् कालस्तु शीतोष्ण वर्षाभेदात् त्रिधा मतः विद्यात् कालस्तु शीतोष्ण वर्षाभेदात् त्रिधा मतः एवमत्युच्चपूत्यादीनिन्द्रियार्थान्यथा विद्यात् कालस्तु शीतोष्ण वर्षाभेदात् त्रिधा मतः एवमत्युच्चपूत्यादीनिन्द्रियार्थान्यथा विद्यात् कालस्तु शीतोष्ण वर्षाभेदात् त्रिधा मतः स हीनो हीनशीतादिः
स हीनो हीनशीतादिः अतियोगोऽतिलक्षणः अतियोगोऽतिलक्षणः मिथ्यायोगस्तु निर्दिष्टः मिथ्यायोगस्तु निर्दिष्टः विपरीतस्वलक्षणः विपरीतस्वलक्षणः स हीनो हीनशीतादिरतियोगोऽतिलक्षणः स हीनो हीनशीतादिरतियोगोऽतिलक्षणः मिथ्यायोगस्तु निर्दिष्टो विपरीतस्वलक्षणः मिथ्यायोगस्तु निर्दिष्टो विपरीतस्वलक्षणः स हीनो हीनशीतादिरतियोगोऽतिलक्षणः मिथ्यायोगस्तु निर्दिष्टो विपरीतस्वलक्षणः स हीनो हीनशीतादिरतियोगोऽतिलक्षणः मिथ्यायोगस्तु निर्दिष्टो विपरीतस्वलक्षणः कायवाक्चित्तभेदेन कर्मापि विभजेत् त्रिधा कर्मापि विभजेत् त्रिधा कायादिकर्मणो हीना कायादिकर्मणो हीना प्रवृत्तिर्हीनसंज्ञकः प्रवृत्तिर्हीनसंज्ञकः कायवाक्चित्तभेदेन कर्मापि विभजेत् त्रिधा कायवाक्चित्तभेदेन कर्मापि विभजेत् त्रिधा कायादिकर्मणो हीना प्रवृत्तिर्हीनसंज्ञकः कायादिकर्मणो हीना प्रवृत्तिर्हीनसंज्ञकः कायवाक्चित्तभेदेन कर्मापि विभजेत् त्रिधा कायादिकर्मणो हीना प्रवृत्तिर्हीनसंज्ञकः कायवाक्चित्तभेदेन कर्मापि विभजेत् त्रिधा कायादिकर्मणो हीना प्रवृत्तिर्हीनसंज्ञकः अतियोगोऽतिवृत्तिस्तु वेगोदीरणधारणम् विषमाङ्गक्रियारम्भ पतनस्खलनादिकम् अतियोगोऽतिवृत्तिस्तु वेगोदीरणधारणम् विषमाङ्गक्रियारम्भ पतनस्खलनादिकम् अतियोगोऽतिवृत्तिस्तु वेगोदीरणधारणम् विषमाङ्गक्रियारम्भ पतनस्खलनादिकम् अतियोगोऽतिवृत्तिस्तु वेगोदीरणधारणम् विषमाङ्गक्रियारम्भ पतनस्खलनादिकम् भाषणं सामिभुक्तस्य रागद्वेषभयादि च कर्म प्राणातिपातादि दशधा यच्च निन्दितम् मिथ्यायोगः समस्तोऽसौ इह वा मुत्र वा कृतम् भाषणं सामिभुक्तस्य रागद्वेषभयादि च कर्म प्राणातिपातादि दशधा यच्च निन्दितम् मिथ्यायोगः समस्तोऽसाविह वा मुत्र वा कृतम् भाषणं सामिभुक्तस्य
रागद्वेषभयादि च कर्म प्राणातिपातादिदशधा यच्च निन्दितम् मिथ्यायोगः समस्तोऽसाविहवामुत्रवाकृतम् भाषणं सामिभुक्तस्य रागद्वेषभयादि च कर्म प्राणातिपातादिदशधा यच्च निन्दितम् मिथ्यायोगः समस्तोऽसाविहवामुत्रवाकृतम् निदानमेतद्दोषाणाम् कुपितास्तेन नैकधा कुर्वन्ति विविधान् व्याधीन् शाखाकोष्ठास्थि सन्धिषु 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 शाखारक्तादयस्त्वक्च बाह्यरोगायनं हि तत् तदाश्रयामशव्यङ्ग गण्डालज्जर्बुदादयः बहिर्भागाश्च दुर्नाम गुल्मषोफादयो गदाः शाखारक्तादयस्त्वक्च बाह्यरोगायनं हि तत् तदाश्रयामशव्यङ्गगण्डालज्जर्बुदादयः बहिर्भागाश्च दुर्नाम गुल्मषोफादयो गदाः शाखारक्तादयस्त्वक्च बाह्यरोगायनं हि तत् तदाश्रयामशव्यङ्गगण्डालज्जर्बुदादयः बहिर्भागाश्च दुर्नाम गुल्मषोफादयो गदाः शाखारक्तादयस्त्वक्च बाह्यरोगायनं हि तत् तदाश्रयामशव्यङ्गगण्डालज्जर्बुदादयः बहिर्भागाश्च दुर्नाम गुल्मषोफादयो गदाः अन्तः कोष्ठो महास्रोतः आमपक्वाशयाश्रयः तत्स्थानाच्छद्यतीसार कासश्वासोदरज्वराः अन्तर्भागं च शोफार्शो गुल्मवीसर्पविद्रधि अन्तः कोष्ठो महास्रोत आमपक्वाशयाश्रयः तत्स्थानाच्छद्यतीसार कासश्वासोदरज्वराः
अन्तर्भागं च शोभार्शो गुल्मवीसर्पविद्रधिक् अन्तर्भागं च शोभार्शो गुल्मवीसर्पविद्रधिक् अन्तः कोष्ठो महास्रोत आमपक्वाशयाश्रयः तत्स्थानाच्छर्यतीसारकाशश्वासोदरज्वराः अन्तर्भागं च शोभार्शो गुल्मवीसर्पविद्रधिक् अन्तः कोष्ठो महास्रोत आमपक्वाशयाश्रयः तत्स्थानाच्छर्यतीसारकाशश्वासोदरज्वराः अन्तर्भागं च शोभार्शो गुल्मवीसर्पविद्रधिक् शिरोहृदयबस्त्यादि मर्माण्यस्नां च सन्धयः मर्माण्यस्नां च सन्धयः तन्निबद्धाः शिरास्नायुः कण्डराद्याश्च मध्यमः कण्डराद्याश्च मध्यमः शिरोहृदयबस्त्यादिमर्माण्यस्नां च सन्धयः शिरोहृदयबस्त्यादिमर्माण्यस्नां च सन्धयः तन्निबद्धाः शिरास्नायुकण्डराद्याश्च मध्यमः तन्निबद्धाः शिरास्नायुकण्डराद्याश्च मध्यमः शिरोहृदयबस्त्यादिमर्माण्यस्नां च सन्धयः तन्निबद्धाः शिरास्नायुकण्डराद्याश्च मध्यमः शिरोहृदयबस्त्यादिमर्माण्यस्नां च सन्धयः तन्निबद्धाः शिरास्नायुकण्डराद्याश्च मध्यमः रोगमार्गस्थितास्तत्र यक्ष्मपक्षवधार्दिताः मूर्धादिरोगाः सन्ध्यस्थि त्रिकशूलग्रहादयः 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 स्रंसव्यासव्यधस्वाप सादरुक्तोदभेदनम् सङ्गाङ्गभङ्गसङ्कोच वर्तहर्षणतर्षणम् स्रंसव्यासव्यधस्वापसादरुक्तोदभेदनम् सङ्गाङ्गभङ्गसङ्कोचवर्तहर्षणतर्षणम् स्रंसव्यासव्यधस्वापसादरुक्तोदभेदनम् सङ्गाङ्गभङ्गसङ्कोचवर्तहर्षणतर्षणम् स्रंसव्यासव्यधस्वापसादरुक्तोदभेदनम् सङ्गाङ्गभङ्गसङ्कोचवर्तहर्षणतर्षणम् कम्पपारुष्यसौशिर्य कम्पपारुष्यसौशिर्य
शोषस्पन्दनवेष्टनम् स्तम्भः कषायरसतात् वर्णस्यावोरुणोऽपि वा कर्माणि वायोः पित्तस्य दाहरागोष्मपाकिताः कम्पपारुष्यसौशिर्यशोषस्पन्दनवेष्टनम् स्तम्भः कषायरसता वर्णस्यावोरुणोऽपि वा कर्माणि वायोः पित्तस्य दाहरागोष्मपाकिताः कम्पपारुष्यसौशिर्यशोषस्पन्दनवेष्टनम् स्तम्भः कषायरसता वर्णस्यावोरुणोऽपि वा कर्माणि वायोः पित्तस्य दाहरागोष्मपाकिताः कम्पपारुष्यसौशिर्यशोषस्पन्दनवेष्टनम् स्तम्भः कषायरसता वर्णस्यावोरुणोऽपि वा कर्माणि वायोः पित्तस्य दाहरागोष्मपाकिताः स्वेदः क्लेदस्रुतिः सदनं मूर्छनं मदः कटुकाम्लौ रसौ वर्णः पाण्डुरारुणवर्जितः स्वेदः क्लेदस्रुतिः कोथः सदनं मूर्छनं मदः कटुकाम्लौ रसौ वर्णः पाण्डुरारुणवर्जितः स्वेदः क्लेदस्रुतिः कोथः सदनं मूर्छनं मदः कटुकाम्लौ रसौ वर्णः पाण्डुरारुणवर्जितः स्वेदः क्लेदस्रुतिः कोथः सदनं मूर्छनं मदः कटुकाम्लौ रसौ वर्णः पाण्डुरारुणवर्जितः श्लेष्मणस्नेहकाठिन्य कण्डूषितत्वगौरवम् बन्धोपलेपस्तैमित्य शोभापत्यति निद्रताः वर्णश्वेतो रसौ स्वादु लवणौ चिरकारिता श्लेष्मणस्नेहकाठिन्यकण्डूषितत्वगौरवम् बन्धोपलेपस्तैमित्य शोभापत्यति निद्रताः वर्णश्वेतो रसौ स्वादु लवणौ चिरकारिता श्लेष्मणस्नेहकाठिन्यकण्डूषितत्वगौरवम् बन्धोपलेपस्तैमित्य शोभापत्यति निद्रताः वर्णश्वेतो
स्वादुलवणौ चिरकारिता श्लेष्मणस्नेहकाठिन्यकण्डूषीतत्वगौरवम् बन्धोपलेपस्तैमित्यशोभापक्यतिनिद्रताः वर्णश्वेतोरसौ स्वादुलवणौ चिरकारिता इत्यशेषामयव्यापि यदुक्तं दोषलक्षणम् दर्शनाद्यैरवहितः तत्सम्यगुपलक्षयेत् व्याध्यवस्थाविभागज्ञः पश्यन्नार्तान् प्रतिक्षणम् इत्यशेषामयव्यापि यदुक्तं दोषलक्षणम् दर्शनाद्यैरवहितस्तत्सम्यगुपलक्षयेत् व्याध्यवस्थाविभागज्ञः पश्यन्नार्तान् प्रतिक्षणम् इत्यशेषामयव्यापि यदुक्तं दोषलक्षणम् दर्शनाद्यैरवहितस्तत्सम्यगुपलक्षयेत् व्याध्यवस्थाविभागज्ञः पश्यन्नार्तान् प्रतिक्षणम् इत्यशेषामयव्यापि यदुक्तं दोषलक्षणम् दर्शनाद्यैरवहितस्तत्सम्यगुपलक्षयेत् व्याध्यवस्थाविभागज्ञः पश्यन्नार्तान् प्रतिक्षणम् अभ्यासात् प्राप्यते दृष्टिः कर्मसिद्धिप्रकाशिनी रत्नादिसदसज्ञानम् न शास्त्रादेव जायते अभ्यासात् प्राप्यते दृष्टिः कर्मसिद्धिप्रकाशिनी रत्नादिसदसज्ञानं न शास्त्रादेव जायते अभ्यासात् प्राप्यते दृष्टिः कर्मसिद्धिप्रकाशिनी रत्नादिसदसज्ञानं न शास्त्रादेव जायते अभ्यासात् प्राप्यते दृष्टिः कर्मसिद्धिप्रकाशिनी रत्नादिसदसज्ञानं न शास्त्रादेव जायते दृष्टापचारजः कश्चित् पूर्वापराधजः तत्सङ्कराद्भवत्यन्यः व्याधिरेवं त्रिधा स्मृतः दृष्टापचारजः कश्चित् पूर्वापराधजः तत्सङ्कराद्भवत्यन्यो व्याधिरेवं त्रिधा स्मृतः दृष्टापचारजः कश्चित् पूर्वापराधजः तत्सङ्कराद्भवत्यन्यो व्याधिरेवं त्रिधा स्मृतः दृष्टापचारजः कश्चित्
कश्चित् पूर्वापराधजः तत्सङ्कराद्भवत्यन्यो व्याधिरेवं त्रिधा स्मृतः यथा निदानं दोषोत्थः कर्मजो हेतुभिर्विना महारम्भोल्पके हेतौ आतङ्को दोषकर्मजः यथा निदानं दोषोत्थः कर्मजो हेतुभिर्विना महारम्भोल्पके हेतावातङ्को दोषकर्मजः यथा निदानं दोषोत्थः कर्मजो हेतुभिर्विना महारम्भोल्पके हेतावातङ्को दोषकर्मजः यथा निदानं दोषोत्थः कर्मजो हेतुभिर्विना महारम्भोल्पके हेतावातङ्को दोषकर्मजः विपक्षशीलनात् पूर्वः कर्मजः कर्मसंशयात् गच्छत्युभयजन्मातु दोषकर्मक्षयात् क्षयम् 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 द्विधा स्वपरतन्त्रत्वात् व्याधयोऽन्त्याः पुनर्द्विधा पूर्वजाः पूर्वरूपाख्याः जाताः पश्चादुपद्रवाः द्विधा स्वपरतन्त्रत्वाद् व्याधयोऽन्त्याः पुनर्द्विधा पूर्वजाः पूर्वरूपाख्या जाताः पश्चादुपद्रवाः द्विधा स्वपरतन्त्रत्वाद् व्याधयोऽन्त्याः पुनर्द्विधा पूर्वजाः पूर्वरूपाख्या जाताः पश्चादुपद्रवाः द्विधा स्वपरतन्त्रत्वाद् व्याधयोऽन्त्याः पुनर्द्विधा पूर्वजाः पूर्वरूपाख्या जाताः पश्चादुपद्रवाः यथा स्वजन्मोपशयाः स्वतन्त्राः स्पष्टलक्षणाः विपरीतास्ततोऽन्येतु विद्यादेवं
विद्यादेवं मलानपि यथा स्वजन्मोपशया स्वतन्त्रा स्पष्टलक्षणाः यथा स्वजन्मोपशया स्वतन्त्रा स्पष्टलक्षणाः विपरीतास्ततोऽन्ये तु विद्यादेवं मलानपि विपरीतास्ततोऽन्ये तु विद्यादेवं मलानपि यथा स्वजन्मोपशया स्वतन्त्रा स्पष्टलक्षणाः विपरीतास्ततोऽन्ये तु विद्यादेवं मलानपि यथा स्वजन्मोपशया स्वतन्त्रा स्पष्टलक्षणाः विपरीतास्ततोऽन्ये तु विद्यादेवं मलानपि ताल्लक्ष्ययेदवहितः विकुर्वाणान् प्रतिज्वरम् ताल्लक्ष्ययेदवहितो विकुर्वाणान् प्रतिज्वरम् ताल्लक्ष्ययेदवहितो विकुर्वाणान् प्रतिज्वरम् तेषां प्रधानप्रशमे प्रशमोषाम्यतस्तथा पश्चाच्चिकित्सेत्तूर्णं वा बलवन्तमुपद्रवम् तेषां प्रधानप्रशमे प्रशमोषाम्यतस्तथा तेषां प्रधानप्रशमे प्रशमोषाम्यतस्तथा पश्चाच्चिकित्सेत्तूर्णं वा बलवन्तमुपद्रवम् तेषां प्रधानप्रशमे प्रशमोषाम्यतस्तथा पश्चाच्चिकित्सेत्तूर्णं वा बलवन्तमुपद्रवम् तेषां प्रधानप्रशमे प्रशमोषाम्यतस्तथा पश्चाच्चिकित्सेत्तूर्णं वा बलवन्तमुपद्रवम् व्याधिक्लिष्टशरीरस्य पीडाकरतरो हि सः व्याधिक्लिष्टशरीरस्य पीडाकरतरो हि सः विकारनामा कुशलः न जिह्रीयात् कदाचन न हि सर्वविकाराणां नामतोऽस्ति ध्रुवा स्थितिः विकारनामा कुशलो न जिह्रीयात् कदाचन न हि सर्वविकाराणां नामतोऽस्ति ध्रुवा स्थितिः विकारनामा कुशलो न जिह्रीयात् कदाचन न हि सर्वविकाराणां नामतोऽस्ति ध्रुवा स्थितिः विकारनामा कुशलो न जिह्रीयात् कदाचन न हि सर्वविकाराणां नामतोऽस्ति ध्रुवा स्थितिः स एव कुपितो दोषः समुत्थानविशेषतः स्थानान्तराणि च प्राप्य विकारान् कुरुते बहून्
स एव कुपितो दोषः समुत्थानविशेषतः स एव कुपितो दोषः समुत्थानविशेषतः स्थानान्तराणि च प्राप्य विकारान् कुरुते बहून् स्थानान्तराणि च प्राप्य विकारान् कुरुते बहून् स एव कुपितो दोषः समुत्थानविशेषतः स्थानान्तराणि च प्राप्य विकारान् कुरुते बहून् स एव कुपितो दोषः समुत्थानविशेषतः स्थानान्तराणि च प्राप्य विकारान् कुरुते बहून् तस्माद्विकारप्रकृतिः अधिष्ठानान्तराणि च बुद्ध्वा हेतुविशेषांश्च शीघ्रं कुर्यादुपक्रमम् तस्माद्विकारप्रकृतिरधिष्ठानान्तराणि च बुद्ध्वा हेतुविशेषांश्च शीघ्रं कुर्यादुपक्रमम् बुद्ध्वा हेतुविशेषांश्च शीघ्रं कुर्यादुपक्रमम् तस्माद्विकारप्रकृतिरधिष्ठानान्तराणि च बुद्ध्वा हेतुविशेषांश्च शीघ्रं कुर्यादुपक्रमम् तस्माद्विकारप्रकृतिरधिष्ठानान्तराणि च बुद्ध्वा हेतुविशेषांश्च शीघ्रं कुर्यादुपक्रमम् दूष्यं देशं बलं कालम् अनलं प्रकृतिं वयः सत्त्वं सात्म्यं तथाहारम् अवस्थाश्च पृथग्विधाः दूष्यं देशं बलं कालमनलं प्रकृतिं वयः दूष्यं देशं बलं कालमनलं प्रकृतिं वयः सत्त्वं सात्म्यं तथाहारमवस्थाश्च पृथग्विधाः सत्त्वं सात्म्यं तथाहारमवस्थाश्च पृथग्विधाः दूष्यं देशं बलं कालमनलं प्रकृतिं वयः सत्त्वं सात्म्यं तथाहारमवस्थाश्च पृथग्विधाः दूष्यं देशं बलं कालमनलं प्रकृतिं वयः सत्त्वं सात्म्यं तथाहारमवस्थाश्च पृथग्विधाः सूक्ष्मसूक्ष्मा समीक्ष्यैषां दोषौषधनिरूपणे यो वर्तते चिकित्सायां न स स्खलति जातुचित् सूक्ष्मसूक्ष्मा समीक्ष्यैषां दोषौषधनिरूपणे यो वर्तते चिकित्सायां न स स्खलति जातुचित् सूक्ष्मसूक्ष्मा समीक्ष्यैषां दोषौषधनिरूपणे यो वर्तते चिकित्सायां न स स्खलति जातुचित्
सूक्ष्मसूक्ष्मा समीक्ष्येषां दोषौषधनिरूपणे यो वर्तते चिकित्सायां न स स्खलति जातुचित् गुर्वल्पव्याधिसंस्थानम् सत्त्वदेहबलाबलात् दृश्यतेऽप्यन्यथाकारम् तस्मिन्नवहितो भवेत् गुर्वल्पव्याधिसंस्थानं सत्त्वदेहबलाबलात् दृश्यतेऽप्यन्यथाकारं तस्मिन्नवहितो भवेत् गुर्वल्पव्याधिसंस्थानं सत्त्वदेहबलाबलात् दृश्यतेऽप्यन्यथाकारं तस्मिन्नवहितो भवेत् गुर्वल्पव्याधिसंस्थानं सत्त्वदेहबलाबलात् दृश्यतेऽप्यन्यथाकारं तस्मिन्नवहितो भवेत् गुरुं लघुमिति व्याधिं कल्पयंस्तु भिषग्ब्रुवः अल्पदोषाकलनया पथ्ये विप्रतिपद्यते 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 ततोऽल्पमल्पवीर्यं वा गुरुव्याधौ प्रयोजितम् उदीरयेत्तरां रोगान् संशोधनमयो गतः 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 शोधनं त्वतियोगेन विपरीतं विपर्ययेत् क्षिणुयान्नमलानेव केवलं वपुरस्यति शोधनं त्वतियोगेन विपरीतं विपर्ययेत् क्षिणुयान्नमलानेव केवलं वपुरस्यति
क्षिणुयान्नमलानेव केवलं वपुरस्यति शोधनं त्वतियोगेन विपरीतं विपर्ययेत् क्षिणुयान्नमलानेव केवलं वपुरस्यति शोधनं त्वतियोगेन विपरीतं विपर्ययेत् क्षिणुयान्नमलानेव केवलं वपुरस्यति अतोऽभियुक्तः सततं सर्वमालोच्य सर्वथा तथा युञ्जीत भैषज्यम् आरोग्याय यथा ध्रुवम् अतोऽभियुक्तः सततं सर्वमालोच्य सर्वथा तथा युञ्जीत भैषज्यमारोग्याय यथा ध्रुवम् अतोऽभियुक्तः सततं सर्वमालोच्य सर्वथा तथा युञ्जीत भैषज्यमारोग्याय यथा ध्रुवम् अतोऽभियुक्तः सततं सर्वमालोच्य सर्वथा तथा युञ्जीत भैषज्यमारोग्याय यथा ध्रुवम् वक्ष्यन्ते तः परं दोषाः वृद्धिक्षयविभेदतः पृथक् त्रीन् विद्धि संसर्गः त्रिधा तत्र तु तान्नव वक्ष्यन्ते तः परं दोषा वृद्धिक्षयविभेदतः पृथक् त्रीन् विद्धि संसर्गस्त्रिधा तत्र तु तान्नव वक्ष्यन्ते तः परं दोषा वृद्धिक्षयविभेदतः पृथक् त्रीन् विद्धि संसर्गस्त्रिधा तत्र तु तान्नव वक्ष्यन्ते तः परं दोषा वृद्धिक्षयविभेदतः पृथक् त्रीन् विद्धि संसर्गस्त्रिधा तत्र तु तान्नव त्रीनेव समया वृद्ध्या षडेकस्यातिशायने त्रयोदश समस्तेषु षड्व्येकातिशयेन तु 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 एकं तुल्याधिकैषट्च तारतम्यविकल्पनात् पञ्चविंशतिमित्येवम्
पञ्चविंशतिमित्येवं वृद्धैः क्षीणैश्च तावतः एकं तुल्याधिकैषट्च तारतम्यविकल्पनात् पञ्चविंशतिमित्येवं वृद्धैः क्षीणैश्च तावतः एकं तुल्याधिकैषट्च तारतम्यविकल्पनात् पञ्चविंशतिमित्येवं वृद्धैः क्षीणैश्च तावतः एकं तुल्याधिकैषट्च तारतम्यविकल्पनात् पञ्चविंशतिमित्येवं वृद्धैः क्षीणैश्च तावतः एकैकवृद्धिसमता क्षयैषट्ते पुनश्च षट् एकैकवृद्धिसमता क्षयैषट्ते पुनश्च षट् एकक्षयद्वन्द्ववृद्ध्या सविपर्यययापिते भेदाद्विषष्टिर्निर्दिष्टाः त्रिषष्टस्वास्थ्यकारणम् एकक्षयद्वन्द्ववृद्ध्या सविपर्यययापिते भेदाद्विषष्टिर्निर्दिष्टास्त्रिषष्टस्वास्थ्यकारणम् एकक्षयद्वन्द्ववृद्ध्या सविपर्यययापिते भेदाद्विषष्टिर्निर्दिष्टास्त्रिषष्टस्वास्थ्यकारणम् एकक्षयद्वन्द्ववृद्ध्या सविपर्यययापिते भेदाद्विषष्टिर्निर्दिष्टास्त्रिषष्टस्वास्थ्यकारणम् संसर्गाद्रसरुधिरादिभिस्तथैषाम् दोषांस्तु क्षयसमताविवृद्धिभेदैः आनन्त्यं तरतमयोगतश्च यातान् जानीयादवहितमानसो यथा स्वम् संसर्गाद्रसरुधिरादिभिस्तथैषां दोषांस्तु क्षयसमताविवृद्धिभेदैः आनन्त्यं तरतमयोगतश्च यातान् जानीयादवहितमानसो यथा स्वम् संसर्गाद्रसरुधिरादिभिस्तथैषां दोषांस्तु क्षयसमताविवृद्धिभेदैः आनन्त्यं तरतमयोगतश्च यातान् जानीयादवहितमानसो यथा स्वम् संसर्गाद्रसरुधिरादिभिस्तथैषां दोषांस्तु क्षयसमताविवृद्धिभेदैः
आनन्त्यं तरतमयोगतश्च याताञ्जानीयादवहितमानसो यथा स्वम्। इति श्रीवैद्यपतिसिंहगुप्तसूनुश्रीमद्वाग्भटविरचितायाम् अष्टाङ्गहृदयसंहितायाम् सूत्रस्थाने दोषभेदीयो नाम 12 अध्यायः।